नमो नमः। सर्वेषाम् अस्मिन् व्याख्याने स्वागतम्। अद्य तावत् न्यायसिद्धान्तमुक्तावल्यां मङ्गलस्य समाप्तिफलकत्वम् इति विषयमाधारीकृत्य विचारः प्रवर्तते। विगतव्याख्यानेपि स एव विषयः प्रतिपादितः आसीत्। तत्रैव ये विषयाः इदानीं परित्यक्ताः सन्ति ते इदानीं विचार्यन्ते। प्रथमं तावत् एतत् प्रतिपादितमासीत् यत् अविगीतशिष्टाचारविषयत्वेन मङ्गलस्य सफलत्वं साध्यते। सफलत्वं नाम बलवद् अनिष्टाजनकत्वे सति इष्टसाधन तथा च मङ्गलस्य बलवद् अनिष्टाजनकत्वे सति इष्टसाधनत्वं साधनीयं। तत्र च हेतुर्भवति अविगीतशिष्टाचारविषयत्वं। तत्रापि अयं हेतुः सम्यक्तया व्याख्यातः आसीत्। तथा च शिष्टत्वं नाम फलसाधनतांशे भ्रान्तिरहितत्वं, पुनश्च अभिगितत्वं नाम बलवद् अनिष्टाननुबन्धित्वम्, आचारश्च अत्र कृतिवाचकः गृह्यते। तथा च हेतुस्वरूपं भवति बलवद् अनिष्टाननुबन्धित्वविशिष्ट कृतिसाध्यत्वं। तत्रापि अयमंशोऽपि योजितः भवति फलसाधनतांशे भ्रान्तिरहितत्वं। तथा च बलवदनिष्टाननुबन्धित्वविशिष्ट फलसाधनतांशे भ्रान्तिरहित कृतिसाध्यत्वम्। अत्र कृतिविषयत्वम् अत्र हेतुविधया समुपस्थाप्यते। पुनश्च बलवद् अनिष्टाननुबन्धित्वविशिष्ट इष्टसाधनत्वं साध्यत्वेन प्रतिपाद्यते। तथा च सफलत्वं नाम वस्तुतः इष्टसाधनत्वम्। यतोहि फलं किञ्चित् इष्टं भवेत्, अन्यथा तु तादृशं फलसाधनत्वम् अनुपयोगी भवति। तर्हि कीदृशं फलं तत्र अपेक्षितं भवति? दृष्टं फलं यदि संभवति चेत् तर्हि अदृष्टं फलं न कल्प्यते। तर्हि किं नाम तत्र दृष्टं फलं विद्यते? अत्र उच्यते ग्रन्थारम्भे मङ्गलाचरणं विधीयते। तर्हि दृष्टं फलं तत्र भवति समाप्तिरेव। तर्हि समाप्तेरेव फलत्वं कल्पनीयं मङ्गलाचरणस्य। तर्हि मङ्गलाचरणस्य फलं भवति समाप्तिः इति आगतम्। तत्र तावत् प्रश्नः समुदेति। यतोहि ग्रन्थारम्भे एव विचारकाले एतत् समुपस्थापितम् आसीत् यत् अनेकत्र ग्रन्थेषु सत्यपि मङ्गलाचरणे समाप्तिर्न दृश्यते। पुनश्च अनेकत्र ग्रन्थेषु असत्यपि मङ्गलाचरणे समाप्तिर्दृश्यते। तर्हि अनया रीत्या अन्वयव्यभिचारः व्यतिरेकव्यभिचारश्च प्राप्तौ भवतः। सति चैवं यदि अन्वयव्यभिचारः व्यतिरेकव्यभिचारश्च प्राप्तौ भवतः तर्हि तयोः कथं दूरीकरणं? तयोः निरासः करणीयः। तत्र इदानीं प्रथमं तावत् यत्र मङ्गलं न दृश्यते तत्र समाप्तिः कथं जायते एतदर्थं, यतोहि इदं भवति व्यतिरेकव्यभिचारः। मङ्गलासत्त्वेपि समाप्तिर्दृश्यते, कारणाभावेपि कार्यं दृश्यते। तर्हि एतादृशं यत् दृश्यते अनुभवपथम् आयाति तस्य समाधानं कथं करणीयं? तत्र उच्यते इत्थञ्च
इत्थं च नाम अत्र अनया रीत्या मंगलस्य समाप्तिफलकत्वे सिद्धे यत्र मंगलं न दृश्यते तत्रापि जन्मान्तरीयं तत्कल्प्यते। यथा धूमं प्रति वह्नेः कारणता यदि सिद्धा अस्ति, सा च सिद्धा एव अस्माभिरनुभूयते, तर्हि धूमं प्रति मंगलस्य कारणता यदि सिद्धा अस्ति तर्हि यत्र धूमः दृश्यते वह्निश्च न दृश्यते तत्रापि अप्रत्यक्षो वह्निः कल्प्यते। तथैव अत्रापि यत्र मंगलं न दृश्यते तत्र जन्मान्तरीयं तन्मंगलं कल्प्यते, यतो हि न हि कारणाभावे कार्यं भवितुमर्हति। मंगलस्य समाप्तिं प्रति कारणता तु पूर्वोक्तरीत्या सिद्धा एव, तर्हि यत्र समाप्तिर्दृश्यते मंगलं च नैव दृश्यते तत्र मंगलं जन्मान्तरीयमासीत् इति कल्प्यते। जन्मान्तरे यथा अनेकत्र एवं भवति, यत्कर्म इदानीं नैव कृतम् अस्मिन् जन्मनि, परन्तु तस्य कर्मणः फलं यदि अस्मिन् जन्मनि लभ्यते तर्हि एवमेव कल्पनीयं भवति यत् तस्य कर्मणः आचरणं विगतजन्मनि कृतं स्यात्। तथैव अत्रापि यत्र मंगलं न दृश्यते तत्रापि जन्मान्तरीयं तन्मंगलं कल्प्यते। तर्हि अनया रीत्या व्यतिरेकव्यभिचारस्य वारणं भवति। अन्वयव्यभिचारः कथं वारणीयः? यतो हि तत्र तु मंगलं दृश्यते, कादम्बर्यादौ मंगलं दृश्यते, प्रभूतं मंगलं दृश्यते। सत्यपि प्रभूते मंगलाचरणे कादम्बर्यादौ ग्रन्थे समाप्तिर्न दृश्यते, तर्हि सा समाप्तिः कथं व्याख्येया? तत्र अन्वयव्यभिचारः कथं वारणीयः? तत्र उच्यते, भोः इदं तु भवान् अपि स्वीकरिष्यति यत् वह्निशमनं प्रति जलस्य कारणता भवति, परन्तु यदि कस्मिंश्चित् वने अग्निः प्रज्वलितः, दावानलः प्रज्वलितः, तर्हि तत्र स्वल्पेन जलेन तस्य वह्नेः शमनं न भवति, शान्तिर्न भवति। तथैव अत्रापि यत्र मंगले सत्यपि समाप्तिर्न दृश्यते तत्र बलवत्तरः विघ्नः अस्ति इति बोद्धव्यम्। किं वा विघ्नप्राचुर्यम् अस्ति इति बोद्धव्यम्। तथा च यथा प्रचुरवह्नेः शमनं प्रचुरेण जलेनैव कर्तुं शक्यते, तथैव प्रचुरस्य विघ्नस्य शमनं विघातः प्रचुरेणैव मंगलाचरणेन कर्तुं शक्यते। तथा च तत्र प्रचुरः विघ्नः नासीत्, प्रचुरः विघ्नस्तु आसीत्, परन्तु प्रचुरं तथा मंगलाचरणं नासीत्, यादृशं मंगलाचरणं तत्रापेक्षितं स्यात्। अतएव तत्र समाप्तिर्न दृश्यते। तथा च प्रचुरस्यैव अस्य बलवत्तर विघ्न निवारणे कारणत्वं बोध्यम्। प्रचुरमेव मंगलाचरणं प्रचुर विघ्न निराकरणे कारणं भवति, निवारणे कारणं भवति। तत्र प्रचुरस्य मंगलाचरणस्य असत्वात् तत्र विघ्न निवारणं न भवति, समाप्तिर्न भवति इति बोद्धुं शक्यते। तत्र काचिदपि समस्या नास्ति। तथा च अनया रीत्या एवं मंगलाचरणस्य समाप्तिं प्रति कारणत्वं सिद्धं भवति। समाप्तिं प्रति कारणत्वे सिद्धे इदमपि तत्र अवगन्तव्यं यत् मंगलस्य समाप्तिं प्रति साक्षात् कारणता न भवति। कथं सा कारणता भवेत्? विघ्नध्वंसद्वारैव मंगलस्य समाप्तिं प्रति कारणता।
यदि विघ्नध्वंसो न जनितः तर्हि तत्र समाप्तिर्न जन्यते। यथा घटनिर्माणं प्रति घटं निर्मातुं जनस्य कुम्भकारस्य दण्डव्यापारः अपेक्षितः भवति। दण्डव्यापारः अस्ति चेत् तदानीमेव घटनिर्माणं भवति। दण्डव्यापारेण किं क्रियते? दण्डव्यापारः चक्रे भ्रमिम् उत्पादयति। भ्रमौ उत्पन्नायां सत्यां घटस्तत्र उत्पन्नो भवति। तर्हि घटं प्रति दण्डस्य कारणता भवति, परन्तु भ्रमेः तत्र व्यापारता। तथैव अत्रापि मङ्गलस्य समाप्तिं प्रति कारणता भवति, परन्तु तत्र विघ्नध्वंसस्य व्यापारता भवति। अत एव प्राचीनाः एवं वदन्ति यत् विघ्नध्वंसस्तु मङ्गलस्य द्वारम् इति आहुः प्राञ्चः। तर्हि प्राचीनाः, तत्र नवीनानां किमपि अन्यद् मतं भवति तत् अग्रे प्रतिपादनीयम्। इदं तावत् प्राचीनानां मतं भवति। ते वदन्ति मङ्गलस्य फलं भवति समाप्तिः, विघ्नध्वंसस्तु मङ्गलस्य व्यापारः भवति। कथं व्यापारता? व्यापारस्य लक्षणं विधीयते। यथा तत्र एवम् अवगन्तव्यं, करणं भवति किमपि, करणस्य कश्चन व्यापारो भवति, व्यापारानन्तरं फलोत्पत्तिः। तथा च करणं व्यापारः फलम् अनया रीत्या अवगन्तुं शक्यते। तर्हि करणं तदेव भवति यद् व्यापारवद् भवति। व्यापारवत् असाधारणं कारणं करणम् इति रीत्या करणस्य लक्षणं प्रस्तूयते। व्यापारः कः भवति? तज्जन्यत्वे सति तज्जन्यजनकत्वं व्यापारत्वं, तत् नाम करणं। तथा च करणजन्यत्वे सति करणजन्यव्यापारजन्यत्वम् आगच्छति कार्ये। तत्र तज्जन्यत्वे सति तज्जन्यजनकत्वं यदा उच्यते तत् नाम करणं, करणजन्यो भवति व्यापारः, पुनश्च करणजन्यं यत् फलं भवति तस्य जनकोऽपि भवति व्यापारः। अतएव एतद्द्वयमपि तत्र संघटितं भवति। तज्जन्यत्वे सति तज्जन्यजनकत्वम्, एतत् तत्पदेन करणः ग्राह्यः, पुनश्च करणं ग्राह्यं, पुनश्च तस्य जन्यत्वं व्यापारे नेयं, तज्जन्यजनकत्वमपि व्यापारे नेयं। तथा च अनया रीत्या तज्जन्यत्वे सति तज्जन्यजनकत्वं व्यापारलक्षणं गच्छति। एतादृशव्यापारलक्षणं गच्छति विघ्नध्वंसे। अत्र किमपि अन्यदपि अवगन्तव्यम् अवशिष्यते। यतो हि नैयायिकाः एवं ब्रुवते यत् किञ्चित् प्रति कारणं न भवति। कारणकार्ययोः मध्ये कश्चन सम्बन्धः अपेक्षितः भवति। एतादृशः कश्चन सम्बन्धः अवश्यमेव स्यात्, तदानीमेव किमपि कारणं भवितुमर्हति, किमपि अन्यत् कार्यं भवितुमर्हति। यदि तादृशः सम्बन्धः नास्ति तर्हि कार्यकारणभावः न स्वीकर्तुं शक्यते। तर्हि अयं सम्बन्धः कीदृशः? अस्य सम्बन्धस्य विषये नैयायिकाः ब्रुवते यत् एषः सम्बन्धः प्रत्यासत्तिनाम्ना व्यवह्रियते। प्रत्यासत्तिः। तथा च अयम् अभिप्रायः कारणं पूर्वं भवति, कार्यं पश्चात् भवति। पश्यतु, उदाहरणम् एकं गृहीत्वा, यदा कपालमस्ति तदानीं घटः नास्ति। घटः कालान्तरे अस्तित्वं प्राप्नोति।
घटः कालान्तरे उत्पन्नो भवति। अतएव द्वयोः अभिन्नता नास्ति। नैयायिकाः एवं ब्रुवते। सांख्यानां तथा तत्र मतं भवति यत् कारणकार्ययोः कार्यकारणयोरभिन्नता, अतएव ते सत्कार्यवादिनः। नैयायिकास्तु वदन्ति कार्यकारणयोरभिन्नता न भवति। कुतो न भवति? तत्र कारणमिदं संक्षेपतः अवगन्तुं शक्यते। यस्तावद् उपयोगः कार्यस्य तादृशः उपयोगः कारणस्य न भवितुमर्हति। घटेन जलानयनं कर्तुं शक्यं, परन्तु न कपालेन जलानयनं कर्तुं शक्यम्। वस्त्रेण लज्जानिवृत्तिः कर्तुं शक्या, परन्तु न तन्तुभिः लज्जानिवृत्तिः कर्तुं शक्या। तर्हि द्वयोः व्यापारः भिन्नः, उपयोगः अन्यः। तर्हि द्वयोः कथम् एकरूपता भवेत्, अभिन्नता भवेत्? न अभिन्नता भवितुमर्हति। तर्हि कारणं भिन्नं, कार्यं पृथक्। यस्तावत् घटं क्रेतुम् आपणं गच्छति, सः घटमानीय आगच्छति, न तु कपालमानीय। तर्हि व्यवहाराः अपि तथैव भवन्ति। घट कपालयोः भिन्नतां स्वीकृत्यैव अस्माकं सर्वेषामपि व्यवहाराः प्रचलन्ति। तर्हि द्वयोरभेदस्तु सर्वथा अपि व्यवहारविरुद्धः स्वीकर्तुं न शक्यः। तर्हि कथं कार्यकारणभावः भवेत् कपालघटयोः? सांख्या एवं वदन्ति, भो यदि घटकपालयोः यदि अभेदः नास्ति, तर्हि द्वयोः मध्ये कश्चन सम्बन्धः न भवितुमर्हति। अतएव ते वदन्ति सत्कार्यवाद इति। नैयायिकाः ब्रुवते, भोः एवं नास्ति, अपि तु प्रत्यासत्या नियमनं कर्तुं शक्यते। प्रत्यासत्यैव नियमनं क्रियते। का तावत् प्रत्यासत्ति? भिन्न भिन्नेषु स्थलेषु विभिन्नाः प्रत्यासत्तयः भवन्ति। यथा एकं समवायिकारणं भवति, अपरम् असमवायिकारणं भवति, तृतीयं तावत् निमित्तकारणं भवति। पुनश्च एकमेव निमित्तकारणं सर्वत्र न भवति। तत्र एकस्मिन्नेव कार्ये उत्पाद्ये अनेकानि निमित्तकारणानि भवन्ति। तर्हि सर्वेषां प्रत्यासत्तिर्भिन्ना भिन्ना भवति। एकैव प्रत्यासत्तिः सर्वेषां न भवति। तर्हि अत्रापि यदि मङ्गलाचरणस्य समाप्तिं प्रति कारणत्वं स्वीक्रियते, तर्हि कः क्रमः? एकः कार्यकारणभावः स्वीकरणीयः भविष्यति मङ्गलसमाप्त्योर्मध्ये। मङ्गलं कारणं, समाप्तिश्च कार्यम्। तर्हि प्रत्यासत्तिर्नाम कार्यकारणयोः एकस्मिन्नेव स्थले समावेशः, एकस्मिन्नेव स्थले विद्यमानता। यदि एवमस्ति तदानीमेव किञ्चित् कारणं भवितुमर्हति, नान्यथा। यतोहि यदि एकत्र द्वयोः विद्यमानता, तदानीमेव वक्तुं शक्यते यत् इदं कारणम्, इदं तु कारणं न भवति। यस्तावत् दण्डः कुम्भकारस्य समीपे विद्यते, कुम्भकारेण प्रयुक्तो भवति चक्रभ्रमेः उत्पादनार्थं, स एव दण्डः घटं प्रति कारणीभूतः, न तु अरण्यस्थो दण्डः। कुतः? प्रत्यासत्यभावात्। अरण्यस्थो दण्डः अरण्ये विद्यमानः प्रत्यासन्नो न भवति। कथं सः कारणं भवेत्? तर्हि यस्तावत् प्रत्यासन्नः स एव कारणम्। तर्हि मङ्गलसमाप्त्योः मध्ये कार्यकारणभावः स्वीकर्तव्यः। पुनश्च मङ्गलविघ्नध्वंसयोर्मध्ये कार्यकारणभावः स्वीकर्तव्यः। अथ च विघ्नध्वंस समाप्त्योर्मध्ये कार्यकारणभावः स्वीकर्तव्यः। तर्हि मङ्गलं समाप्तिं प्रति कारणम् इति यदा प्रतिपाद्यते, तदा कार्यकारणभावत्रयं स्वीकर्तव्यम्। तत्र व्याख्यातारः आत्मनिष्ठप्रत्यासत्या कार्यकारणभावं प्रतिपादयन्ति।
शरीरनिष्ठ प्रत्यासत्या कार्यकारणभावं प्रतिपादयन्ति। तत्र भिन्नापि काचन अन्यापि पद्धतिस्तत्र भवति। तदेतत् सर्वमहं नैव प्रतिपादयिष्यामि। केवलम् आत्मनिष्ठ प्रत्यासत्यैव कार्यकारणभावं प्रतिपादयितुम् अत्र अहं प्रवृत्तः। तथा प्रतिपादने बोधने सौकर्यं भविष्यति। अन्यासां प्रत्यासत्तीनां तु अवगमः कर्तुं शक्यते कालान्तरे व्याख्यान पठनकाले। तत्र इदं प्रथमं विचारणीयं। का नाम समाप्तिः? समाप्तिपदार्थः कः? ग्रन्थस्य समाप्तिः यदा उच्यते तर्हि ग्रन्थस्य समाप्तिः कः? तत्र उच्यते वस्तुतः चरमवर्णध्वंसः समाप्तिः। चरमो यो वर्णः ग्रन्थस्य तस्य यः ध्वंसः स ध्वंस एव समाप्तिः। तर्हि चरमवर्णध्वंसः समाप्तिः। यदि चरमवर्णध्वंसः समाप्तिः इति प्रतिपाद्यते तर्हि पश्यतु चरमवर्णध्वंसः कुत्र स्थितो भवति? चरमवर्णो नाम शब्दः। शब्दः कुत्र तिष्ठति? शब्दः आकाशे तिष्ठति। नैयायिकानां सिद्धान्तः भवति यत् शब्दः आकाशे तिष्ठति। केन सम्बन्धेन? समवायसम्बन्धेन। तर्हि यत्र शब्दः तिष्ठति तत्रैव शब्दस्य ध्वंसोऽपि भवेत्। तर्हि शब्दस्य ध्वंसः समवाय स्वरूपसम्बन्धेन तिष्ठति आकाशे। मङ्गलाचरणं कीदृशं भवति? मङ्गलाचरणं भवति स्वापकर्षबोधको व्यापारः मङ्गलाचरणम्। तादृशो व्यापारः मङ्गलाचरणमुच्यते यः व्यापारः स्वस्य अपकर्षं बोधयति। किं वा? परोत्कर्षबोधको व्यापारः मङ्गलाचरणम्। उभयथापि प्रतिपाद्यते, परन्तु यथा कथञ्चिदपि भवतु व्यापारः कुत्र तिष्ठति? शरीरे। यतोहि यदा प्रणम्यते देवः तर्हि यदा देवः प्रणम्यते तर्हि एतादृशः व्यापारः अस्माकं शरीरे भवति। हस्तयोजनरूपो व्यापारः अस्माकं शरीरे भवति। तर्हि व्यापारस्य आश्रयता कुत्र? शरीरे। तर्हि व्यापारस्तिष्ठति शरीरे। चरमवर्णध्वंसः तिष्ठति आकाशे। विघ्नध्वंसस्य विषये चर्चा करणीया। को नाम विघ्नः? विघ्नः वस्तुतः अदृष्टविशेष एव, पापविशेषः। पापविशेष एव विघ्नः। तर्हि पापं कुत्र तिष्ठति? पापं तु आत्मनि तिष्ठति, आत्मविशेषगुणः। तर्हि पापध्वंसः कुत्र तिष्ठेत्? आत्मन्येव। तथा च पापध्वंसः आत्मनि तिष्ठति, विघ्नध्वंसः आत्मनि तिष्ठति। तर्हि एवं रीत्या पश्यतु का स्थितिः। विघ्नध्वंसः आत्मनि तिष्ठति, पुनश्च एषः विघ्नध्वंसः आत्मनि तिष्ठति, पुनश्च समाप्तिः आकाशे तिष्ठति, मङ्गलाचरणं शरीरे तिष्ठति। तर्हि अधिकरणत्रयं सञ्जातम्। त्रयाणाम् एतेषाम् एकत्र स्थले विद्यमानता नास्ति। कार्यकारणयोः एकत्र स्थले विद्यमानता अपेक्षिता, तदानीमेव कार्यकारणभावः सम्भवति। तर्हि कथं कार्यकारणभावो भवेत् इति प्रश्ने नैयायिकाः वदन्ति, भोः अत्र अनया रीत्या कार्यकारणभावः सम्पादनीयः। तर्हि त्रयः कार्यकारणभावाः अनया रीत्या प्रतिपाद्यन्ते। स्वप्रतियोगी चरमवर्णानुकूल कृतिमत्वसम्बन्धेन समाप्तिं प्रति, स्वानुकूल कृतिमत्वसम्बन्धेन मङ्गलाचरणं कारणम्। एवं पश्यतु। स्वं नाम चरमवर्णध्वंसः, यतोहि चरमवर्णध्वंसः एव समाप्तिः। स्वं नाम चरमवर्णध्वंसः, तस्य प्रतियोगी कः भवति? चरमवर्णः। चरमवर्णानुकूल, चरमवर्ण उच्चारणानुकूल
या कृतिः व्यापारस्तु शरीरे विद्यते परन्तु चरमवर्णोच्चारणानुकूला कृतिः कुत्र तिष्ठति आत्मनि तिष्ठति तर्हि कृतिमत्वं कुत्र विद्यते आत्मनि तथा च चरमवर्णानुकूलकृतिमत्वसम्बन्धेन समाप्तिः कुत्र तिष्ठति आत्मनि तिष्ठति पुनश्च तत्रैव स्वानुकूलकृतिमत्वसम्बन्धेन मङ्गलाचरणमपि तिष्ठति मङ्गलाचरणं यद्यपि शरीरे विद्यते परन्तु शरीरे मङ्गलाचरणं कुतो विद्यते तत्र कारणमिदं यतो हि स्वापकर्षबोधको व्यापारः मङ्गलाचरणं तर्हि व्यापाराश्रयता शरीरे तर्हि व्यापारस्य शरीरे विद्यमानता परन्तु स एव व्यापारः यः व्यापारः शरीरे समवायसम्बन्धेन तिष्ठति यतो हि व्यापारो नाम क्रिया क्रियाश्रयो भवति क्रियाश्रयं भवति शरीरं तर्हि क्रियावतो समवायसम्बन्धात् क्रियाश्रयं भवति शरीरं परन्तु क्रियानुकूला या कृतिः सा कृतिः कुत्र विद्यते क्रियानुकूला कृतिः आत्मनि विद्यते अतएव स्वानुकूलकृतिमत्वसम्बन्धेन आत्मनि तिष्ठति मङ्गलाचरणं तर्हि मङ्गलाचरणम् आत्मनि तिष्ठति तत्रैव समाप्तिरपि विद्यते द्वयोः एकत्र समावेशात् एकत्र विद्यमानत्वात् कार्यकारणभावः भवितुमर्हति तत्र काचित् समस्या नास्ति अपरथा विघ्नध्वंस समाप्त्योरपि अनयैव रीत्या कार्यकारणभावः कर्तुं शक्यते तत्र एवं वक्तव्यं स्वप्रतियोगिचरमवर्णानुकूलकृतिमत्वसम्बन्धेन समाप्तिं प्रति स्वरूपसम्बन्धेन किं वा विशेषणतासम्बन्धेन तत्र नामान्तरं भवति स्वरूपसम्बन्धस्य ग्रन्थेषु अनेकत्र भवान् अनया रीत्या अपि इदं लब्धुं शक्नोति स्वरूपसम्बन्धेन कुत्रचित् उल्लेखो भवेत् कुत्रचित् वा विशेषणतासम्बन्धे रूपेण उल्लेखः भवेत् तर्हि विशेषणतासम्बन्ध द्वयोः किमपि अन्तरं नास्ति भेदः नास्ति तर्हि स्वरूपसम्बन्धेन विघ्नध्वंसः कारणं तर्हि विघ्नध्वंसस्य कारणता सिद्धा भवति समाप्तिं प्रति तथापि कार्यकारणभावः भवितुमर्हति पुनश्च स्वरूपसम्बन्धेन विघ्नध्वंसं प्रति स्वानुकूलकृतिमत्वसम्बन्धेन मङ्गलाचरणं कारणं तर्हि स्वरूपसम्बन्धेन विघ्नध्वंसः कुत्र तिष्ठति आत्मनि तस्मिन्नेव आत्मनि यत्र तावत् विघ्नध्वंसः स्वरूपसम्बन्धेन विद्यमानः तत्रैव आत्मनि मङ्गलाचरणमपि स्वानुकूलकृतिमत्वसम्बन्धेन विद्यमानमस्ति तर्हि अनया रीत्या मङ्गलाचरणस्य समाप्तिं प्रति कारणतायाः निर्वाहः भवति एकवारं पुनरपि संक्षेपेण वदामि तत्र कार्यकारणभावत्रयम् एकः कार्यकारणभावः मङ्गलसमाप्त्योः तर्हि चरमवर्णध्वंसरूपाया समाप्तिः तस्याः समाप्तेः अधिकरणं भवति यद्यपि आकाशं परन्तु समवायसम्बन्धेन तस्याधिकरणम् आकाशं भवति परन्तु स्वप्रतियोगिचरमवर्णानुकूलकृतिमत्वसम्बन्धेन तस्यैव अधिकरणम् आत्मा भवति तत्रैव आत्मनि स्वानुकूलकृतिमत्वसम्बन्धेन मङ्गलाचरणं तिष्ठति यद्यपि तन्मङ्गलाचरणं समवायसम्बन्धेन शरीरे विद्यते परन्तु स्वानुकूलकृतिमत्वसम्बन्धेन तदेव मङ्गलाचरणम् आत्मनि तिष्ठति तथा च अनया रीत्या द्वयोः आत्मनिष्ठप्रत्यासत्तित्वं भवति यतो हि द्वयोः आत्मनि विद्यमानता आत्मनि एकत्र समावेशः द्वयोः भवति तस्मात् कारणात् समाप्तिं प्रति मङ्गलाचरणस्य कारणता निर्वहति अथ च समाप्तिं प्रति मङ्गलाचरणस्य कारणता निर्वाहार्थं विघ्नध्वंसस्यापि समाप्तिं प्रति कारणता निर्वाहः अपेक्षितः अथ च विघ्नध्वंसं प्रति मङ्गलस्य कारणता निर्वाहोऽपि अपेक्षितः तदर्थमेव कार्यकारणभावद्वयम् अतिरिक्तमपि स्वीक्रियते तदुच्यते स्वरूपसम्बन्धेन विघ्नध्वंसं प्रति स्वानुकूलकृतिमत्वसम्बन्धेन मङ्गलाचरणं कारणम्
यतो हि स्वरूप संबंधेन विघ्न ध्वंसः आत्मनि तिष्ठति। तस्मिन्नेव आत्मनि मंगलाचरणं स्वानुकूल कृतिमत्व संबंधेन विद्यमानं भवति। तत्रैव च आत्मनि स्वरूप संबंधेन विघ्न ध्वंसः अस्ति, पुनश्च स्वप्रतियोगी चरम वर्णानुकूल कृतिमत्व संबंधेन समाप्तिरपि तत्रैव आत्मनि विद्यते। अस्माद् हेतोः अनया रीत्या यदा कार्यकारण भावः कल्प्यते तदा काचित् समस्या न भवति। तथा च अनया रीत्या कार्यकारण भावः यदा कल्प्यते तेन पूर्वस्मिन् जन्मनि यदि मंगलाचरणं कृतमस्ति तेनापि मंगलाचरणेन अस्मिन् जन्मनि समाप्तेः निर्वाहः भवितुमर्हति, तत्र समस्या नास्ति। यतो हि आत्मनिष्ठ प्रत्यासत्या कार्यकारणभावस्तत्रापि भवितुमर्हति। यस्मिन्नेव आत्मनि समाप्तिर्विद्यते स्वप्रतियोगी चरम वर्णानुकूल कृतिमत्व संबंधेन, तस्मिन्नेव आत्मनि स्वानुकूल कृतिमत्व संबंधेन मंगलाचरणमपि विद्यते। तर्हि अनया रीत्या कार्यकारण भावे स्वीकारे काचिदपि समस्या न भवति, मंगलाचरणस्य समाप्तिं प्रति कारणता स्वीकृता भवति, तेनैव निर्वाहः भवति इति प्राचीनाः वदन्ति। तथा च प्राचीनानां नये अनया रीत्या मंगलस्य समाप्तिं प्रति कारणत्वं कल्प्यते। तर्हि मंगलस्य फलं किं भवति? समाप्तिः भवति। विघ्नध्वंसस्तु मंगलस्य द्वारं भवति, व्यापारभूतमस्ति। तथा च एवं वक्तुं शक्यते यत्र नास्तिकादौ ग्रन्थेषु नास्तिकप्रणीतेषु ग्रन्थेषु समाप्तिर्न दृश्यते तत्र एवं अनुमातुं शक्यते नास्तिकात्मा जन्मान्तरीय मंगलवान् ग्रन्थसमाप्तेः। यतो हि ग्रन्थसमाप्तिं प्रति मंगलाचरणस्य कारणता भवति। तथैव यदि समाप्तिर्दृश्यते तर्हि नास्तिकादीनां ग्रन्थेषु जन्मान्तरीय मंगलस्य अनुमितिः कर्तुं शक्या इति ते प्राचीनाः वदन्ति। नवीनास्तु अत्र कञ्चन दोषं पश्यन्ति। कस्तावत् दोषः? पश्यतु, यथा कश्चन जनः बुद्धिमान् नास्ति, परन्तु कविता निर्माणे चतुरः, तथा च कदाचित् हास्यरूपेण एवमपि श्रूयते शास्त्रेषु भ्रष्टा कवयो भवन्ति इति। तर्हि मंगलाचरणं ग्रन्थारम्भे प्रभूतं करोति, परन्तु तथा तस्य प्रतिभा नास्ति ग्रन्थसमाप्तिकरणाय। ग्रन्थलेखने तस्य प्रतिभा नास्ति, सः ग्रन्थं नैव लिखितुं पारयति। तर्हि तत्र प्रभूतं मंगलाचरणमस्ति, परन्तु ग्रन्थसमाप्तिर्न भवति। तर्हि किं करणीयं? किं वक्तव्यं? कस्मात् कारणात् ग्रन्थसमाप्तिर्न जायते? भवान् नैवं वक्तुं शक्नोति तत्र यत् विघ्नवशात् तत्र समाप्तिर्न जाता। कुतः? यतो हि स्पष्टतः एव प्रतीयते यत् ग्रन्थनिर्मातुं येन प्रतिज्ञा कृता, ग्रन्थनिर्माणे यो जनः प्रवृत्तः स मूर्खः, प्रतिभासम्पन्नः नास्ति, बुद्धिसम्पन्नः नास्ति। तर्हि बुद्धिसम्पन्नः प्रतिभासम्पन्नः यदि स जनः नास्ति तर्हि समाप्तिः कथं भवितुमर्हति? तत्र समाप्तिः विघ्नवशात् नैव सञ्जाता इति स्वीकरणं तु सम्यक् न प्रतिभाति, अनुचितमाभाति। अतएव नव्याः नाम गङ्गेशोपाध्याय प्रभृतयः नव्यनैयायिकाः एवं वदन्ति
यत् मंगलाचरणस्य वस्तुतः फलं समाप्तिर्न भवति, किन्तु मंगलाचरणस्य फलं केवलं विघ्नध्वंसः। ते एवं वदन्ति यत् मंगलाचरणस्य फलं भवति विघ्नध्वंसः। नव्यास्तु तदेव प्रोच्यते मुक्तावल्यां, नव्यास्तु मंगलस्य विघ्नध्वंस एव फलम्, समाप्तिस्तु बुद्धि प्रतिभादि कारण कलापात्। मंगलस्य किं फलमस्ति? विघ्नध्वंस एव मंगलस्य फलम्। समाप्तिं प्रति मंगलस्य कारणतैव नास्ति। कुतः कारणता नास्ति? तत्र कारणमिदं यत् सत्त्वे यत् सत्त्वं निश्चितं भवति तस्यैव तं प्रति कारणत्वं स्वीकर्तव्यम्। अत्र तु नैवमस्ति। अतएव मंगलस्य समाप्तिं प्रति कारणत्वं नैव स्वीकर्तव्यम्। तर्हि समाप्तिं प्रति कस्य कारणत्वं भवति? केषां कारणत्वं भवति? नव्यनैयायिकाः वदन्ति समाप्तिस्तु बुद्धिप्रतिभादिकारणकलापात्। तथा च बुद्धिप्रतिभादिकारणकलापात् समाप्तिर्भवति। यदि बुद्धिः अस्ति चेत्, प्रतिभा अस्ति चेत् तदानीमेव समाप्तिः ग्रन्थस्य भवितुमर्हति। नान्यथा बुद्धिप्रतिभादीनाम् असत्त्वे तु समाप्तिर्न भवितुमर्हति। अतएव नव्यनैयायिकाः मंगलस्य विघ्नध्वंसफलकतां स्वीकुर्वन्ति, समाप्तिफलकतां न स्वीकुर्वन्ति। तथा च अनया रीत्या मंगलस्य तदिदमपि कारणं, मंगलस्य समाप्तिफलकत्वं स्वीकर्तव्यं, विघ्नध्वंसफलकत्वं वा स्वीकर्तव्यम्, अत्र विद्यते सन्देहः। यतो हि मंगलस्य सफलत्वम् अस्ति न वा इत्यपि अनुमानद्वारैव निर्णीतम्। अनुमानद्वारैव निर्णीतम् अविगीतशिष्टाचारविषयत्वात्। तर्हि अविगीतशिष्टाचारविषयत्वात् मंगलस्य सफलत्वं साधितं। तर्हि किं तस्य फलं? मंगलजन्यं फलं किं भवति? समाप्तिर्वा भवति, विघ्नध्वंसो वा भवति इति तत्र विचारणीयं भवति। तर्हि यदि समाप्तिं प्रति मंगलस्य कारणत्वं स्वीक्रियते, अर्थात यदि मंगलस्य समाप्तिफलकत्वं स्वीक्रियते, तत्र विघ्नध्वंसफलकत्वमपि स्वीकर्तव्यमेव। यतो हि विघ्नध्वंसफलकत्वे असति समाप्तिफलकत्वं मंगलस्य साक्षात् न संभवति। तत्र कारणमिदं यत् मंगलाचरणं यदि विघ्नध्वंसं न जनयति चेत् तर्हि तन्मंगलाचरणं समाप्तिमपि न जनयति। अतएव कादम्बर्यादौ ग्रन्थेषु मंगले प्रभूते सत्यपि विघ्नध्वंसा जननात् समाप्तिर्न भवति। तथैव अन्यत्रापि ग्रन्थेषु यत्र विघ्नध्वंसो न जायते मंगलाचरणेन तत्र समाप्तिर्न जन्यते। तर्हि मंगलाचरणस्य यदि विघ्नध्वंसजनकत्वं स्वीक्रियते, विघ्नध्वंसफलकत्वं स्वीक्रियते, तत्र कार्यकारणभाव स्वीकारे लाघवं भवति। एक एव कार्यकारणभावः कल्पनीयः। आत्मनिष्ठप्रत्यासत्या कार्यकारणभावे स्वीक्रियमाणे एक एव कार्यकारणभावः स्वीकर्तव्यः। स्वरूपसम्बन्धेन विघ्नध्वंसं प्रति स्वानुकूलकृतिमत्वसम्बन्धेन मंगलाचरणं कारणम्। एतदेव पर्याप्तम्। यदा तु मंगलाचरणस्य समाप्तिफलकत्वं स्वीक्रियते तदा तु कार्यकारणभावत्रयम्। एकः कार्यकारणभावः मंगलसमाप्त्योः मध्ये, अन्यः कार्यकारणभावः मंगलविघ्नध्वंसयोर्मध्ये, तृतीयः कार्यकारणभावः विघ्नध्वंससमाप्त्योः मध्ये। तर्हि यद्यपि विघ्नध्वंससमाप्त्योः मध्ये तु कार्यकारणभावः तदानीमपि कल्पनीयः यदि मंगलाचरणस्य समाप्तिफलकता न स्वीक्रियते तदानीमपि। परन्तु
मंगलस्य समाप्ति कारणता नैव स्वीकर्तव्या इति लाघवं तु भविष्यत्येव। अतएव नव्यनैयायिकाः वदन्ति यत् लघु मार्गः सम्यक् भवति, तेनैव गन्तव्यं, तर्हि मंगलस्य विघ्नध्वंस एव फलमिति स्वीकर्तव्यम्। समाप्तिः कथं भवति? समाप्तिः मंगलाचरणेन न भवति। बुद्धिप्रतिभादिकारणसमूहस्तत्र अपेक्षितो भवति। यदि बुद्धिप्रतिभादिकारणसमूहस्तत्र विद्यते तर्हि समाप्तिस्तत्र भवति। यदि बुद्धिप्रतिभादिकारणसमूहः नास्ति तर्हि समाप्तिस्तत्र न भवति। इदानीं तावत् प्रश्नः भवति यत् कदाचित् एवं भवितुमर्हति यत् कुत्रचित् स्थले केनचित् मंगलाचरणं विहितं, परन्तु मंगलाचरणं कृतमस्ति, परन्तु तत्र विघ्न एव नासीत्। विघ्नस्य असत्वात् विघ्नध्वंसः नैव उत्पादयितुं शक्यते। यदि विघ्न एव नास्ति, यतोहि ध्वंसं प्रति प्रतियोगिनोऽपि कारणता भवति। विनाशस्तस्यैव भवति यस्य विद्यमानता। यस्य विद्यमानतैव नास्ति तस्य विनाशो न भवति। तर्हि यस्य विघ्न एव नास्ति तत्र कृतमपि मंगलाचरणं निष्फलं भविष्यति। तदेव इदानीम् आशंक्यते। न च एवं स्वतः सिद्ध विघ्न विरहवता कृतस्य मंगलस्य निष्फलत्वापत्तिरिति वाच्यम्। तथा च यः कश्चन जनः स्वतः सिद्ध विघ्न विरहवान्, अर्थात् स्वतः एव तत्रात्मनि विघ्नः नासीत्, तर्हि तत्र स्थले कृतमपि मंगलं निष्फलं भविष्यति इति वाच्यं न च वाच्यम्। अर्थात् अनया रीत्या मंगलस्य निष्फलत्वे संजातेपि काचित् समस्या न भवति। कुतो न भवति? इष्टापत्तेः। तत्र तु मंगलस्य निष्फलत्वम् इष्टमेव। तत्र तु मंगलस्य निष्फलत्वम् इष्टमेव, इष्टापत्तेः। विघ्नशङ्कया तदाचरणात्, विघ्नस्य आशङ्कया तदाचरणं भवति, मंगलाचरणं भवति। तथैव च शिष्टाचारोऽपि। शिष्टानां तादृश एव आचारः यत् यदि मंगलं क्रियते अस्माद् हेतोः यत् यदि विघ्नः अस्ति चेत् तर्हि स विघ्नः ध्वस्तो भविष्यति। तर्हि विघ्नशङ्कया मंगलाचरणात्। तथैव च शिष्टाचारोऽपि विद्यते। शिष्टानां तथैव आचारः। शिष्टानां नाम फलसाधनतांशे भ्रान्तिरहितानां। पूर्वं प्रतिपादितमासीत्। शिष्टपदस्य अर्थः भवति फलसाधनतांशे भ्रान्तिरहितत्वम्। तर्हि फलसाधनतांशे तत्र तेषां निश्चयः अस्ति, भ्रान्तिर्नास्ति। प्रमात्मकः अयं निश्चयः विद्यते यत् विघ्नध्वंसः मंगलाचरणेन नश्यति। तर्हि विघ्नध्वंसः मंगलाचरणेन नश्यति। अनया रीत्या यज्ज्ञानमस्ति, यः निश्चयः विद्यते, तस्य निश्चयस्य कः अभिप्रायः? तस्य निश्चयस्य अयमेव आशयः यत् यदि विघ्नः अस्ति चेत् तर्हि नश्यति। यतोहि यदि विघ्नः नास्ति चेत् तर्हि तस्य नाशः न कर्तुं शक्यः। तर्हि विघ्नशङ्कया तदाचरणात् तथैव शिष्टाचारात्। विघ्नस्य आशङ्कया, विघ्नस्य आशङ्का अस्ति, विघ्नस्य आशङ्कया मंगलाचरणं क्रियते। तथैव च शिष्टाचारोऽपि विद्यते, शिष्टानाम् आचारोऽपि विद्यते। तथैव ते मंगलम् आचरन्ति। अतएव विघ्नशङ्कया तदाचरणात् तथैव शिष्टाचारात्। न च इदानीं तावत् पुनरपि प्रश्नान्तरं समुपस्थाप्यते। न च तस्य निष्फलत्वे तदबोधकवेदाप्रामाण्यापत्तिरिति वाच्यम्। तस्य नाम मंगलाचरणस्य निष्फलत्वे। यतोहि इदानीम् आशंका समुपस्थापिता आसीत् यत् यत्र विघ्नः नास्ति तत्र यदि मंगलाचरणं कृतमस्ति तर्हि मंगलाचरणस्य निष्फलता। पुनश्च तत्र उच्यते
विधानमस्ति, न कुर्यात् निष्फलं कर्म, निष्फलं यत् कर्म भवति तन्न कुर्यात्, न कुर्यात् निष्फलं कर्म। तर्हि मंगलाचरणस्य तत्र स्थले निष्फलता, निष्फलत्वात् अकरणीयत्वम् आपद्यते, अतएव अकरणीयत्वम् आपतति, अतएव तत्र प्रोच्यते भो तस्य निष्फलत्वे तदबोधक वेदाप्रामाण्यापत्तिः, तदबोधक मंगलाचरण कर्तव्यता बोधक वेदाप्रामाण्यापत्तिः। मंगलाचरणस्य येन वेदेन कर्तव्यता बोध्यते तस्य वेदस्य अप्रामाण्यं भवेत्। इदानीम् अत्रापि विचारणीयं भो, भवान् वदति तद्बोधक वेदाप्रामाण्यापत्तिः, कुत्रैतद्वेदे प्रतिपादितं यद् मंगलाचरणेन मंगलाचरणं करणीयं विघ्नध्वंसं प्रति? यतोहि एतादृशी काचन पंक्तिः, एतादृशं किमपि वाक्यं वेदे तु इदानीं नोपलभ्यते। यदि नोपलभ्यते चेत् तर्हि भवान् कथं वदति तद्बोधक वेदाप्रामाण्यापत्तिः, मंगलाचरणस्य कर्तव्यता बोधक वेदाप्रामाण्यापत्तिः कथं भवान् इति भवान् कथं वदति? तत्र उच्यते शिष्टाचारानुमिता श्रुतिः, शिष्टाचार शिष्टास्तथैव आचरन्ति, यत् वेदे कुत्रचित् विहितमस्ति। तर्हि तत्र मंगलाचरणं कुर्वन्ति, मंगलम् आचरन्ति शिष्टाः, अतएतल्लभ्यते यत् काचित् तादृशी श्रुतिः आसीत् या इदानीम् अनुपलभ्यते। तथा च शिष्टाचार अभिगीत शिष्टाचार विषयत्वात् यदा इष्ट साधनत्वं तत्र अनुमीयते, सफलत्वम् अनुमीयते, तदानीमेव तयैव रीत्या इदमपि सिद्धं भवति यत् तादृशी काचन श्रुतिः आसीत्, अतएव तादृश श्रुत्या मंगलाचरणं विहितमासीत्, अतएव शिष्टास्तावत् मंगलम् आचरन्ति ग्रंथारंभकाले। तस्य वेदस्य अर्थात् अनुमितस्य वेदस्य अप्रामाण्यापत्तिः, अनुमितस्य वेदस्य अप्रामाण्यापत्तिः इति अभिप्रायः। शिष्टाचारानुमिता या श्रुतिः तस्याः श्रुतेः अप्रामाण्यापत्तिः इति अभिप्रायः। इति वाच्यं न च वाच्यं तत्र समाधत्ते ग्रन्थकारः नैवमस्ति। अनया रीत्या वेदस्य अप्रामाण्यं नैव भवति। कुतः? नायं वेदस्य दोषः, अपितु कर्तुरेष दोषः। यतोहि कर्तुरेतत् असामर्थ्यमस्ति। तत्र शिष्टाचारानुमिता श्रुतिः कीदृशी भवति? विघ्नध्वंसकामो मंगलमाचरेत्, विघ्नध्वंसकामः मंगलमाचरेत् इति शिष्टाचारानुमिता श्रुतिः। तर्हि अस्याः शिष्टाचारानुमितायाः श्रुतेः अप्रामाण्यं भविष्यति इति आशंका कर्तुः अभिप्रायः। परन्तु तथा न भवति, तस्य अप्रामाण्यं न भवति। यतोहि विघ्नध्वंसकामो मंगलमाचरेत् अस्य अयम् अभिप्रायः भवति यदि विघ्नः अस्ति चेत् तर्हि स विघ्नः मंगलाचरणेन नश्यति। कदाचिदेवमपि वैद्याः अपि कुर्वन्ति। यदि कस्यचन रोगस्य संभावना भवति तदा ते औषधीः ददति। तत्र औषधिसेवनेन यदि तत्र कश्चन किञ्चित् संक्रमणम् आसीत् तर्हि तस्य संक्रमणस्य निरासः भवति। अतएव तथा विघ्नशङ्कया तदाचरणात् तथैव शिष्टाचारात् इति तदेव बोध्यते। तत्र सति विघ्ने तन्नाशस्यैव वेदबोधितत्वात्। यदि विघ्नाः सन्ति विघ्नस्य सत्तायां तस्य विनाशः भविष्यति इत्येव वेदेन बोध्यते।
तथा च सति विघ्ने तन्नाशस्य विघ्ननाशस्यैव भेदबोधितत्वात् तत्र विघ्नध्वंसकामो मङ्गलमाचरेत् इत्याकारिकायाः अनुमितायाः श्रुतेः अप्रामाण्यं न भवति। तत्र उदाहरणान्तरमपि ग्रन्थकारः प्रतिपादयति। अतएव पापभ्रमेण कृतस्य प्रायश्चित्तस्य निष्फलत्वेपि न तद्बोधकवेदाप्रामाण्यम्। तथा च न केवलं मङ्गलाचरणस्य निराकरणाय विघ्नध्वंसकामनया विधानमस्ति, अपितु पापनिवारणायापि प्रायश्चित्तानां विधानमस्ति। तर्हि पापनिराकरणाय पापनिवारणाय प्रायश्चित्तानां यद्विधानमस्ति तत्र पश्यतु, कस्यचन जनस्य एतादृशी भ्रान्तिः सञ्जाता यत् तेन किञ्चित् पापम् आचरितम्। पश्यतु, किमपि तथा कृतं तेन येन तस्य एतादृशी भ्रान्तिः सञ्जाता यत् तेन कस्यचन प्राणिविशेषस्य, गोः वा कस्यचन अन्यस्य जनस्य हिंसा कृता अस्ति। वस्तुतस्तेन हिंसा न कृता, परन्तु यदि तस्य भ्रान्तिः एतादृशी सञ्जाता तर्हि भ्रान्तिवशात् तस्य पापस्य प्रक्षालनार्थं, शमनार्थं, निराकरणार्थं, शोधनार्थं यदि तेन प्रायश्चित्तम् आचरितं तर्हि तस्य प्रायश्चित्तस्य तु निष्फलता अवश्यमेव। यतो हि पापमेव नास्ति चेत् तर्हि कस्य पापस्य विनाशः करणीयः, कस्य पापस्य ध्वंसः करणीयः, कस्य पापस्य शोधनं करणीयम्। यदि रोग एव नास्ति चेत् तर्हि औषधेन प्रदत्तेन कः रोगः दूरीकर्तव्यः। तर्हि तेन यदि तावत्, यथा इदानीं कोरोना कालः प्रचलति, हस्तप्रक्षालनार्थं विधीयते, बहुधा हस्तप्रक्षालनं करणीयम्। कस्य कृते हस्तप्रक्षालनम् आवश्यकं भवति? यदि हस्ते विषाणवः सन्ति चेत् तर्हि तेषां प्रक्षालनम् आवश्यकं। परन्तु सर्वेषामपि पार्श्वे विषाणवः सन्त्येव इति न वक्तुं शक्यते। परन्तु आशङ्कया सर्वैरपि हस्तानां प्रक्षालनं करणीयं भवति। तर्हि येषां हस्ते विषाणवः सन्ति तेषां यत् हस्तप्रक्षालनं तत्तु सार्थकम्, परन्तु येषां हस्ते विषाणवः न सन्ति तेषां यद् हस्तप्रक्षालनं तत्तु निरर्थकमेव। परन्तु निरर्थकत्वेपि अस्माभिः सर्वैरपि तथा क्रियते। तथैव अत्रापि अवगन्तव्यं, पापभ्रमेण कृतस्य प्रायश्चित्तस्य निष्फलत्वेपि न तस्य तद्बोधकवेदस्य अप्रामाण्यं, प्रायश्चित्तबोधकस्य वेदस्य अप्रामाण्यं। तथैव अत्रापि यदा विघ्नानाम् अभावः, विघ्नाः न सन्ति, तत्र यदि तावत् मङ्गलाचरणं कृतं विघ्ननाशकामनया, तदा विघ्नस्य असत्वात् विघ्नध्वंसस्तु न भवति, परन्तु मङ्गलाचरणस्य निरर्थकता न भवति। अर्थात् मङ्गलाचरणस्य यद्यपि निरर्थकता भवति, परन्तु वेदस्य अप्रामाण्यं न भवति, तद्बोधकस्य वेदस्य अप्रामाण्यं न भवति। यतो हि वेदेन इदमेव बोध्यते यत् अनुमितेन वेदेन इदमेव बोध्यते यत् यदि विघ्नाः सन्ति चेत् तर्हि तेषां विघ्नानां ध्वंसः भवति। अतएव मङ्गलस्य विघ्नध्वंस एव फलं, समाप्तिस्तु बुद्धिप्रतिभादिकारणकलापाद् इति नवीनानां मतम्। तत्र किमपि अन्यदपि अत्र प्रतिपाद्यते। मङ्गलं च विघ्नध्वंसविशेषे कारणम्, विघ्नध्वंसविशेषे च विनायकस्तव पाठादि। एवमुच्यते, तत्र आयाति यत्
सर्वे विघ्नाः शमं यान्ति गणेशस्तव पाठतः। गणेशस्तव पाठतः सर्वे विघ्नाः शमं यान्ति। पुनश्च सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। तर्हि एवमपि श्रूयते। तर्हि विनायकस्तव पाठतः सर्वेषां विघ्नानां शमं भवति इति श्रूयते। तर्हि अत्र मंगलाचरणस्य विघ्नध्वंसं प्रति कारणता प्रतिपादिता, पुनश्च गणेशस्तव पाठस्य विघ्नध्वंसं प्रति कारणता इत्यपि प्रतिपादितम्। तर्हि द्वयोरपि यदि प्रतिकारणता प्रतिपादिता तर्हि तत्र तु समस्या भविष्यति। यत्र मंगलाचरणेन विघ्नध्वंसः जनितः तत्र गणेशस्तव पाठः नास्ति, यत्र तु गणेशस्तव पाठेन विघ्नध्वंसः जनितः तत्र मंगलाचरणं नास्ति। तर्हि कारणाभावे कार्यसत्वम् इति व्यभिचारः भवेत्। तत्र एवं कश्चन प्रष्टुं शक्नोति यद्भोः गणेशस्तव पाठोऽपि मंगलाचरणमेव, परन्तु नैवमस्ति। यतोहि द्वयोः अत्यन्तं पृथक्ता। मंगलं भवति स्वापकर्षबोधकः किं वा स्वावधिक उत्कर्षबोधको व्यापारः। पाठः कः भवति? पाठो भवति कंठताल्वाद्यभिघातरूपः। कंठताल्वादि अभिघातरूपः पाठे तस्य पठनं क्रियते। मंगलाचरणे पठनम् अपेक्षितं न भवति। यदि हस्तयोजनं क्रियते, प्रणामः क्रियते, मुखेन कश्चन शब्दः नोच्चार्यते, तदानीमपि मंगलाचरणं भवति। निधाय हृदि विश्वेशं विधाय गुरुवंदनम्। तर्हि हृदि विश्वेशं निधाय गुरुवंदनं च विधाय इदमेव मंगलाचरणं संजातम्। तत्र मुखतः उच्चारणम् अपेक्षितं नास्ति, पाठे तु उच्चारणम् अपेक्षितं। तर्हि द्वयोः अत्यन्तं भेदः, अत्यन्तं पृथक्ता। तर्हि तत्र व्यभिचारः भवेत्। तत्र व्यभिचारवारणाय एवं प्रोच्यते यत् सर्वेषां विघ्नध्वंसानां प्रति मंगलस्य कारणता न भवति। पुनश्च सर्वत्र विघ्नध्वंसे विनायकस्तव पाठस्यापि कारणता न भवति। तर्हि एवम् उच्यते मंगलाव्यवहितोत्तर जायमानं विघ्नध्वंसं प्रति मंगलस्य कारणता, विनायकस्तव पाठान् व्यवहितोत्तर जायमान विघ्नध्वंसं प्रति विनायकस्तव पाठस्य कारणता। अनया रीत्या कार्यकारणभावः कल्प्यते, तथा च अनया रीत्या कार्यकारणभावे स्वीकारे काचित् समस्या नास्ति। यतोहि मंगलाव्यवहितोत्तरं जायमानो यो विघ्नध्वंसः तं प्रति विनायकस्तव पाठस्य कारणतैव नास्ति। तर्हि तत्र विनायकस्तव पाठस्य असत्त्वेपि, तर्हि तत्र विनायकस्तव पाठस्य असत्त्वेपि तत्र काचित् समस्या नास्ति। यतोहि विनायकस्तव पाठस्य तत्र कारणता नास्ति। यत्र तु विनायकस्तव पाठानन्तरं विघ्नध्वंसः जन्यते तत्र मंगलाचरणस्य कारणता नास्ति। अत्र कश्चन प्रश्नः समुपस्थितः अस्ति मलयकुमारझा महोदयानां, यत् मंगलाचरणस्य आवश्यकता एव अत्र प्रतिपादिता। वस्तुतः भवता यः प्रश्नः समुपस्थाप्यते तस्य अयम् अभिप्रायः यद् मंगलाचरणस्य आवश्यकता एव अत्र प्रतिपादिता अस्ति, अत एव मंगलाचरणं विहितं। मंगलाचरणं यत् प्रारम्भे कृतमस्ति तस्य किम् उद्देश्यम् एतदेव अत्र प्रतिपाद्यते। तथा च उभयथापि दृश्यते इति रीत्या अत्र प्रतिपादितं भवति यत् विघ्नध्वंसं प्रति कुत्रचित् विघ्नध्वंसविशेषे मंगलाचरणं कारणं भवति, कुत्रचित् तु विनायकस्तव पाठस्य कारणता भवति। अत एव उभयत्रापि द्वयोः विद्यमानता अपेक्षिता नास्ति, एकस्यैव विद्यमानता अपेक्षिता। एकेनैव विघ्नध्वंसः कर्तुं शक्यते। अत एव मंगलाचरणस्य विघ्नध्वंसः फलं भवति इति नव्यनैयायिकाः
प्रतिपादयन्ति। तर्हि अद्य अत्रैव त्यजामः, अग्रे आगामिदिने करिष्यते। धन्यवादाः।